ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। चन्द्रशेखर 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 पाहि माम्। चन्द्रशेखर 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 रक्ष माम्। रत्नसानुसरासनं रजताद्रिशृङ्गनिकेतनम् सिञ्जिनीकृतपन्नगेश्वरम् अच्युतानलसायकम् क्षिप्रदग्धपुरत्रयम् त्रिदिवालयैरभिवन्दितम्। चन्द्रशेखरम् आश्रये मम किं करिष्यति वै यमः। पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् फाललोचन जातपावकदग्धमन्मथ विग्रहम् भस्मदिग्धकळेबरम् भवनाशनम् भवम् अव्ययम्। चन्द्रशेखरम् आश्रये मम किं करिष्यति वै यमः। मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहम् देवसिन्धुतरङ्गसीकरसिक्तशुभ्रजटाधरम्। चन्द्रशेखरम् आश्रये मम किं करिष्यति वै यमः। यक्षराजसखम् भगाक्षहरम् भुजङ्गविभूषणम् शैलराजसुतापरिष्कृतचारुवामकळेबरम् श्वेलनीलगळम् परस्वदधारिणम् मृगधारिणम्। चन्द्रशेखरम् आश्रये मम किं करिष्यति वै यमः। कुण्डलीकृतकुण्डलेश्वर कुण्डलम् वृषवाहनम् नारदादिमुनीश्वर स्तुतवैभवम् भुवनेश्वरम् अन्धकान्तकम् आश्रितामरपादपम् शमनान्तकम्। चन्द्रशेखरम् आश्रये मम किं करिष्यति वै यमः। भेषजम् भवरोगिणाम् अखिलापदाम् अपहारिणाम् दक्षयज्ञविनाशनम् त्रिगुणात्मकम् त्रिविलोचनम् भक्तिमुक्तिफलप्रदम् सकलाघसङ्घनिबर्हणम्। चन्द्रशेखरम् आश्रये मम किं करिष्यति वै यमः। भक्तवत्सलम् अर्चितम् निधिम् अक्षयम् हरिदम्बरम् सर्वभूतपतिम् परात्परम् अप्रमेयम् अनुत्तमम् सोमवारुणभूहुतासन सोमपानिखिलाकृतिम्। चन्द्रशेखरम् आश्रये मम किं करिष्यति वै यमः। विश्वसृष्टिविधायिनम् पुनरेव पालन तत्परम् संहरन्तमपि प्रपञ्चम् अशेषलोकनिवासिनम् क्रीडयन्तम् अहर्निशम् गणनाथयूथसमन्वितम्। चन्द्रशेखरम् आश्रये मम किं करिष्यति वै यमः। मृत्युभीतमृकण्डुसूनुकृतस्तवम् शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयम् भवेत्। पूर्णम् आयुररोगिताम् अखिलार्थसम्पदम् आदरम् चन्द्रशेखर एव तस्य ददाति मुक्तिम् अयत्नतः।